श्रीमद वाल्मीकि रामायणम युद्ध कांडम एकोन पंचाशह सर्ग गोरे न शरबंधेन भद्दो दशरतात्मजौ निश्वसंतौ यथा गनागौ शयानौ रुधिरो रोक्षितौ सर्वेति सर्वेते वानर श्रेष्ठाः ससुग्रीव महाबलाः परिवार्य महात्मानौ तस्तु शोक एतस्मिन् अन्तरे रामः प्रत्यबुध्यत वीर्यवान् अस्थिर अस्थिरत्वात् सत् सत्त्वयोगाश्च शरै ततो दृष्ट्वा सरुदिरं निश निषन्नं गाढम मर्पितं भ्रातरं दीनवदन दीनवदनं पर्यदेव यदा यदातुरः किं नु मे सीतया कार्यं लब्धया जीवितेन वा शयानं योध्य पश्यामि भ्रातरं युधि निर्जितम् शक्या सीता मैया नारी मर्त्यलोके विचिन्वता न लक्ष्म सचिव सांपरायिक

भाषितुं येनाद्य बहवो युद्धे निहता राक्षसा शिक्षितौ तस्यामे वाद्यशूरस्त्वं शेषे शे विनिहत शरैः शयानशरतल्पेऽस्मिन् सशोणित परिसृतः शरभूतस्ततो भासि व्रजन्

नीलेन च नलेन च कृतं हि सुमथ सुमहत्कर्म यदन्यै दुष्करं रणे वृक्षराजेन तुष्यामि गोलाङ्गूल गोलाङ्गुलाधिपेन ह च અંગદેન કૃત દ્વિધેન ચ કેસરી ના સંખ્યે ઘોરમ સંપાતિના કૃત ગવયેન ગવાક્ષેણ શરભે ગજેન ચન્ય શિર્ય યુદ્ધ

शत्रु शत्रुस्तस्य ये सर्वे वानरापरिदेवितं वर्य वर्ययां चक्रिरे नेत्रैः कृष् क्रिष, कृष्णेतरेक्षणाः ततः सर्वाण्यनीकानि स्थापयित्वा विभीषणः ततः सर्वान्यनीकानि स्थापयित्वा विभीषणः आजगाम गदापानि त्वरितं यत्र राघवः तं दृष्ट्वा त्वरितं यान्तं नीलाञ्जनचयो योपमं सर्वे मन्यमानास्तु रावणीम् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदि काव्ये युद्धकांडे एकोनपंचाशः सर्गः